अथ शिवप्रातःस्मरणस्तोत्रम्। प्रातः स्मरामि भवभीतिहरं सुरेशं, गङ्गाधरं वृषभवाहनमम्बिकेशं, खट्वाङ्गशूलवरदाभयहस्तमीशं, संसाररोगहरमौषधमद्वितीयम्, संसाररोगहरमौषधमद्वितीयम्। प्रातर्नमामि गिरिशं गिरिजार्धदेहं, सर्गस्थितिप्रलयकारणमादिदेवं, विश्वेश्वरं निखिललोकमनोभिरामं, संसाररोगहरमौषधमद्वितीयम्, संसाररोगहरमौषधमद्वितीयम्। प्रातर्भजामि शिवमेकमनन्तमाद्यं, वेदान्तवेद्यमनघं पुरुषं महान्तं, नामादिभेदरहितं च विकारशून्यं, संसाररोगहरमौषधमद्वितीयम्, संसाररोगहरमौषधमद्वितीयम्। प्रातः समुत्थाय शिवं विचिन्त्य, श्लोकत्रयं ये अनुदिनं पठन्ति, ते पापजातं बहुजन्मसञ्चितं हित्वा पदं यान्ति तदेव शम्भोः, पदं यान्ति तदेव शम्भोः। इति श्री शिवप्रातः स्मरणस्तोत्रं सम्पूर्णम्।